सुतं देवं कृष्ण चाणूरनरं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरु गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखः माश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसुतास्तस्य शाखा गुणप्रवृद्धा विषय प्रवाला अधश्च मूलानि संततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नन्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनौ सुविरूढमूल मासङ्ग षष्ठेन दृढेन चित्वा ततः पदन्तपरिमार्गितव्यै यस्मिन् दतान निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुता पुराणी। निर्मानमोहा जिततङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता दोषा अध्यात्मनित्या विनिवृत्तकामा सुख दुःख संगे गच्छन्द मूढा अधमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः मनश्शक्तानि प्रकृतिं तानि कष्यति यदवाप्नोति यच्चाप्युत्क्रामतीश्वर हि त्वरितानि संयाति वायुर्गन्धः निवासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः पश्यन्त्यात्मन्यवस्थितं यतन्तो प्रकृतात्मा नैनं पश्यन्त तेजसः यदादित्यं गतं तेजो जगद्भासयतीलं यच्चन्द्रोऽसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि चौषधः सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः
पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानपोहनौ च वेदेषु सर्वैरहमेव वेद्यो वेदान्तकृत्वेदविदेव चाहं द्वाविमो पुरुषो लोके क्षरचाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते. तम अंजलि बोलो बेटा. पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो अंजलि आप म्यूट करके बोल सकते हैं. लोकत्रयमाविश्य बिभर्त्य व्यय ईश्वरः यस्माक्षरमतीतोऽह मक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः. यो ममेवं सम्मूढो जानति पुरुषोत्तमं सर्वविद् भजनीमः सर्वभावेन भारत. इति गुह्यतमौ शास्त्रमिदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यक्ष भारत. ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मा विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः. श्रीकृष्णार्पणमस्तु. हरि ओम श्री गुरुभ्यो नमः. हरि ओम. ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै. ॐ शान्ति शान्ति शान्तिः. हरि ओम श्री गुरुभ्यो नमः. हरि ओम.